प्रिय वीक्षकाः, अद्य अस्माभिः साकं साक्षात्काराय उपस्थिता अस्ति कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयस्य भारतीय धर्म तत्त्वज्ञान संस्कृति संकायस्य अधिष्ठात्री अथ च भारतीय ज्ञान परंपरा केन्द्रस्य मुख्यान्वीक्षिका आचार्य कलापिनी अगस्तीवर्या महोदये। वार्तावली कार्यक्रमे भवत्याः हार्दं स्वागतं करोमि। वार्तावल्याः सर्वेभ्यः प्रेक्षकेभ्यः नमो नमः। महोदये, भवती संस्कृतक्षेत्रे कार्यरता अस्ति। भवत्याः अध्ययनाध्यापनप्रवासः कीदृशः एतस्मिन् विषये आदौ ज्ञातुमिहे। महाराष्ट्रराज्यस्य यवत्माल् मण्डले प्राप्तजन्माहम् आरम्भिकं शिक्षणं तत्रैव प्राप्तवती। संस्कृते तत्त्वज्ञाने च अभिरुचिः आसीत्। अतः कविकुलगुरु कालिदास संस्कृत विश्वविद्यालये संस्कृतविषये आचार्यपदवीम् अधिगतवती। अस्मिन्नेव विश्वविद्यालये आचार्याणां मधुसूदन पेन्नावर्याणां मार्गदर्शने विद्यावारिधि पदवीम् अधिगत्य तत्रैव भारतीय दर्शन विभागे अध्यापनकार्ये नियुक्ता अस्मि। सम्प्रति अस्य विभागस्य विभागप्रमुखपदं तथा भारतीय धर्म तत्त्वज्ञान संस्कृति संकायस्य अधिष्ठातृत्वेन कार्यं करोमि। अस्मिन् विश्वविद्यालये 22 वर्षेभ्यः निरन्तरम् अध्ययन अध्यापन संशोधनादि कार्ये आत्मानं नियोज्य संस्कृत सेवां कुर्वन्ती अस्मि। महोदये, कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयस्य भारतीय दर्शन विभागस्य अथ च भारतीय धर्म तत्त्वज्ञान संस्कृति संकायस्य वैशिष्ट्यं संस्कृतक्षेत्रे योगदानविषये च कृपया अस्मद्दर्शकान् बोधयतु। कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयः रामटेकक्षेत्रे महाराष्ट्र सर्वकारेण संस्थापितः संस्कृतस्य एक एव विश्वविद्यालयः, यः 25 वर्षेभ्यः संस्कृतभाषायाः भारतीय ज्ञानपरम्परायाः समाजे प्रचाराय प्रसाराय च संलग्नः वर्तते। विश्वविद्यालये उपलब्धेषु 5 संकायेषु भारतीय धर्म तत्त्वज्ञान संस्कृति संकायः अन्यतमः। अस्मिन् संकाये भारतीय दर्शन विभागः, योग विज्ञान तथा समग्र स्वास्थ्य विभागः इति द्वौ विभागौ कार्यरतौ स्तः। मदीय संकाये कार्यरतस्य योग विज्ञानं तथा समग्र स्वास्थ्य विभागस्य किञ्चित् वैशिष्ट्यं प्रतिपादयितुम् अहम् उत्सहे। महाराष्ट्रे प्रप्रथमं योगशास्त्रे पदव्युत्तर पदवी अभ्यासक्रमः अस्मिन् विश्वविद्यालये आरब्धः। BA योगशास्त्रम्, MA योगशास्त्रं तथा MSc योगविज्ञानम् इत्यादयः अभ्यासक्रमाः प्रचाल्यन्ते। विभागे अस्मिन् ऊर्जस्विनी नाम्ना समग्र स्वास्थ्य केन्द्रस्य सम्यक् क्रियान्वयनम् अभवत्। प्राकृतिकचिकित्सा प्रदानेन सामाजिक उत्तरदायित्वस्य सम्पादनेन सह विभागे अध्ययनरत छात्रेभ्यः प्राकृतिकचिकित्सा पद्धतेः शास्त्रानुगुणं प्रशिक्षणं प्रदीयते। महोदय, मम अग्रिमः प्रश्नः अस्ति यत् भारतप्रशासनस्य उच्चशिक्षामन्त्रालयेन सम्पूर्णभारते IKS सेण्टर् इति भारतीयज्ञानपरम्पराकेन्द्राणि स्थापितानि सन्ति। उच्चशिक्षामन्त्रालयस्य भारतीयज्ञानपरम्पराविभागस्य प्रदत्तकेन्द्राणाम् उद्देश्यं किम् इति श्रोतॄन् प्रतिपादयतु। भारतीयज्ञानपरम्परायाः महत्त्वं समाजे प्रतिष्ठापयितुं तथा संशोधनेन तस्याः गहनम् अध्ययनं कर्तुम् अवसरः कल्पनीयः इति धिया भारतसर्वकारस्य उच्चशिक्षामन्त्रालयेन IKS डिविजन् इत्यस्य स्थापना कृता। अस्मिन् उपक्रमे अयं मन्त्रालयः देशे विभिन्नेभ्यः शैक्षिकसंस्थाभ्यः IKS सेण्टर् प्रददाति। एतेषु केन्द्रेषु भारतीयज्ञानपरम्परायाः विविधानाम् अङ्गानां संशोधनम् एव प्रमुखम् उद्देश्यमस्ति। उच्चशिक्षामन्त्रालयस्य IKS डिविजन् द्वारा अस्य विश्वविद्यालयस्य भारतीयदर्शनविभागाय IKS सेण्टर् प्रदत्तं, यस्य प्रमुखप्रकल्पाधिकारित्वेन दायित्वम् अहं निर्वहामि। अस्मिन् केन्द्रे वर्षद्वये एकः महान् शोधप्रकल्पः अस्माभिः पूर्णतां नीतः, तच्च IKS डिविजन् निमित्तं समर्पितम्। विश्वविद्यालयस्य यूनां शोधछात्राणां सहकार्येण तन्त्रज्ञानस्य उपयोगान् कृत्वा अयं प्रकल्पः आहत्य 450 पृष्ठेषु 8 खण्डेषु पूर्णतां गतः। विश्वविद्यालयस्य संशोधकछात्राणाम् एकः गणः अहोरात्रं कार्यं कृत्वा प्रकल्पम् अमुं पूर्णतां नीतः। महोदय, विश्वविद्यालये भारतीयज्ञानपरम्परा केन्द्रान्तर्गतम् आचरितस्य अस्य महतः शोधप्रकल्पस्य उद्देश्यं तथा स्वरूपं कीदृशमस्ति?
भारतीयज्ञानपरम्परायाम् अयं प्रकल्पः कथं साहाय्यभूतं भवति एतद् विषयं किञ्चित् संक्षेपेण बोधयतु कृपया। भारतीय ज्ञानपरम्परायाः विविधानि स्रोत्रांसि भवन्ति, तेषु पाण्डुलिपीनां महत्त्वपूर्णम् अन्यतमं च स्थानं वर्तते। भारतीय प्राचीन ऋषीणां यद् ज्ञानं विभिन्नेषु शास्त्रेषु प्राप्यते तत् सर्वमपि पाण्डुलिपेषु निबद्धमस्ति। एतेषां पाण्डुलिपीनाम् अध्ययनेन शास्त्राणि रक्षन्ते, तद्गतं ज्ञानमपि शास्त्रमाध्यमेन अध्येतॄणां संशोधकानां च उपयोगाय भवति। प्रकल्पे अस्मिन् न्याय, वैशेषिक, सांख्य, पूर्वमीमांसा इति एतेषां शास्त्राणाम् उपलब्धानाम् आहत्य 31,000 पाण्डुलिपीनां परिचयात्मिका सूची निर्मिता। प्रकल्पोऽयं प्राचीनशास्त्रज्ञानस्य आधुनिकशास्त्रज्ञानेन सह संशोधनात्मकम् अध्ययनं कर्तुम् अवसरं प्रदाय बहुशाखीय अध्ययनस्य मार्गम् उद्घाटयति। तन्त्रज्ञानस्य उपयोगेन शोधप्रकल्पस्य अस्य फलितं समग्रे विश्वे ज्ञानपिपासूनां ज्ञानं वर्धयति, नास्ति अत्र संशयः। अस्य लौकिकप्रयोजनं पश्यामः चेत् छात्रेभ्यः, शोधछात्रेभ्यश्च पाण्डुलिपीनाम् अध्ययनपद्धतिः, तन्त्रज्ञानस्य उपयोगेन तासां संरक्षणोपायाः इत्यादि विषये प्रशिक्षणप्रदानम् अस्य शोधप्रकल्पस्य माध्यमेन सञ्जातम्। अस्य प्रकल्पस्य लौकिकं प्रयोजनं पश्यामः चेत् छात्रेभ्यः, शोधछात्रेभ्यश्च पाण्डुलिपीनाम् अध्ययनपद्धतिः, तन्त्रज्ञानस्य उपयोगेन तासां संरक्षणोपायाः इत्यादि विषये प्रशिक्षणप्रदानम् अस्य शोधप्रकल्पस्य माध्यमेन सञ्जातम्। विविधज्ञानशाखाभिः सम्बद्धानां पाण्डुलिपिगतानां विषयाणाम् अध्ययनेन बहूनां ज्ञानशाखानां विषये ज्ञानसम्पादनस्य, अध्ययनस्य च अवसरनिर्माणम् अनेन शोधप्रकल्पेन साधितम्। पाण्डुलिपीनां सूचीनिर्माणेन भारतस्य संस्कृतेः संरक्षणे योगदानम् अभवत्। अनेन भारतीयबौद्धिकतत्त्वानां वैश्विकी उपयोगिता साधिता वर्तते। तथा च पाण्डुलिपीषु विद्यमानेषु तथ्येषु विविधानां समस्यानां निराकरणोपायाः प्रतिपादिताः। तेषाम् अध्ययनेन समाजे सुव्यवस्था, स्थिरतायाः च स्थापने योगदानं करोति इयं सूची। महोदय, एतस्यां परियोजनान्तर्गतं सूचीपत्रनिर्माणकार्ये सम्पूर्णभारतात् प्रायः 31 पाण्डुलिपीनां वर्णानुक्रमेण सङ्कलनं विहितम्। एतस्मिन् महनीयकार्ये कानि सम्भावनानि समक्षमायातानि? अस्य शोधप्रकल्पस्य पूर्णतायै वर्षद्वयमेव कालावधिः निर्धारितः आसीत्। शोधशीर्षके प्रदत्तानां चतुर्णां शास्त्राणां सम्बद्धपाण्डुलिपीनां संख्या महती आसीत्। तस्मात् वर्षद्वयात्मके कालावधौ प्रकल्पस्य पूर्णता इति प्रथमम् आह्वानम् आसीत्। सम्बद्धपाण्डुलिपीनां प्रत्यक्षम् उपलब्धता सहज शक्या नासीत्, यतोहि पाण्डुलिपयः भारते विविधासु संस्थासु प्रत्यक्षं सूचीमाध्यमेन वा उपलब्धाः आसन्। तस्मात् क्वचित् तासां प्रत्यक्षम् उपलब्धता शक्या आसीत्, क्वचिच्च गौणस्रोतांसि उपयुज्य उपलब्धता शक्या आसीत्। अतः पाण्डुलिपीनाम् उपलब्धता विषये आह्वानम् आसीत्। विविधेभ्यः स्थानेभ्यः अधिगतानां पाण्डुलिपीनां तथ्येषु समानतायाः अभावः आसीत्। सर्वासामपि पाण्डुलिपीनां सूच्यां तथ्यप्रदाने समानता आनयने महत्काठिन्यम् अनुभूतम्। सूचीकरणकार्ये कुशलानां तन्त्रज्ञानानाम् अभावः अपरम् आह्वानम् आसीत्। नूतनानां शोधसहायकानां प्रशिक्षणपुरस्सरं कार्यसम्पादनम् इति महत् आह्वानम्। पाण्डुलिपीषु प्रयुक्तानां विविधानां लिपीनां परिचयज्ञानस्य अभावः अन्यतमम् आह्वानम्। आहत्य 31,000 पाण्डुलिपीनां सूचीनिर्माणकार्यं कठिनतमं कार्यमासीत् खलु। तथापि शोधसहायकानां प्रशिक्षणं, तेषाम् अहोरात्रं श्रमदानं तथा च समाजहिताय कार्यसम्पादनमिति मनसि निधाय कठिनतममपि इदं कार्यं सफलतया समये पूर्णतां गतम्। महोदय, भवत्या अस्मत् कार्यक्रमाय समयः कल्पितः, तदर्थं वार्तावलीदलपक्षतः, दूरदर्शनपरिवारपक्षतः अहं धन्यवाचांसि वितनोमि। धन्यवादाः। नमो नमः।